ध्यानश्लोकम् अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तमुपास्महे। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी। विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम्। गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामाला रत्नं वन्दे नीलात्मजं। श्लोकसारजलाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पदये नमः। मङ्गलं कौसलेन्द्राय महनीय गुणाब्धये चक्रवर्ती तनूजाय सार्वभौमाय मङ्गलम्। संक्षेपरामायणम्। तपस्वाध्यायनिरतं तपस्वी वाग्विदाम्बरं नारदं परिवप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कस्य वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः। चारित्रेण च गो युक्त सर्वभूतेषु गोहितः। विद्वान् कः समर्थश्च कश्चैक प्रियदर्शनः। आत्मवान् को जितक्रोध द्युतिमान् को न सूयगः। कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे। महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरम्। श्रुत्वा चैतत्स्त्रिलोकज्ञ वाल्मीकिर्नारदो वचः। श्रूयतामिति चामन्त्र्य प्रकृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः। मुने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। इक्ष्वाकुवंशप्रभव रामो नाम जनैसुतः। नियतात्मा महावीर्य द्युतिमान् धृतिमान् वशी। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः। विपुलांसो महाबाहु कम्बुग्रीवो महाहनुः। महोरस्तो महेश्वास गूढजत्रुररिन्दमः। आजानुबाहु सुशिरा सुललाटसुविक्रमः। समसमविभक्ताङ्ग स्निग्धवर्णप्रतापवान्। पीनवक्षा विशालाक्ष लक्ष्मीवान् शुभलक्षणः। धर्मज्ञ सत्यसन्धश्च प्रजानां च हितेरतः। यशस्वी ज्ञानसम्पन्न शुचिर्वश्य समाधिमान्। प्रजापतिः समश्रीमान् दातारिपुनिषूदनः। रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता। रक्षिता स्वस्य धर्मस्य
स्वजनस्य च रक्षिता वेदवेदाङ्गतत्त्वज्ञ धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञ स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधु अधीनात्मा विचक्षणः सर्वदा विगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः सजः सर्वगुणोपेत कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः धनवेन समस्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथसुतं प्रकृतीनां हितैर्युक्तं प्रकृतिप्रियकाम्यया यौवराजेन संयोक्तुम् ऐच्छत्प्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्यादकैकयी पूर्वं दत्तवरा देवी वरमेण मयाचत विवासनं च रामस्य भरतस्याभिषेचनं ससत्यवचनाद्राजा धर्मपाशेन संयतः विभासयामास सुतं रामं दशरथप्रियं स जगामवनं वीर प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्या प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणोऽनुजगामः स्नेहाद्विनर्यसम्पन्न सुमित्रानन्दवर्धनः भ्रातरं दयितो भ्रातु सौभ्रात्रमनुदर्शयन् रामस्य दयिता भार्या नित्यं प्राणसमाहिता जनकस्य कुले जाता देवमायेव निर्मिता सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणीयता पौरैरनुगतो दूरं पित्रा दशरथेन च सिंहीवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् गुहमासाद्य धर्मात्मा निषादाधिपतिं प्रियं गुहेन सहितो राम लक्ष्मणेन च सीतया देवनेन वनं गत्वा नदीस्तीर्त्वा बहूदहाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसतं कृत्वा रममाणा वने त्रयः देवगन्धर्वसङ्घाषां तत्र ते न्यवसन् सुखम् चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृतेतु तस्मिन् भरत वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्याय नैच्छद्राज्यं महाबलः स जगाम वनं वीर रामपादप्रसादकः गत्वा तु सुमहात्मानं रामं सत्यपराक्रमम् अयाचत् भ्रातरं रामम् आर्यभावपुरस्त्रितः त्वमेव राजा धर्मज्ञ इति रामं वचो ब्रवीत् रामोऽपि परमोदार सुमुख सुमहायशाक न चैच्छत् पितुरादेशात् राज्यं रामो महाबलः पादुके चास्य राज्याय न्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव
रामपादावुपस्पृशन् नन्दिग्रामे करोद्राज्यं रामागमनकाङ्क्षया गते दूबरदे सीमान् सत्यसन्धो जितेन्द्रियः रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेघाग्रो दण्डकान् प्रविवेशः प्रविश्यतु महारण्यं रामो राजीवलोचनः विरादं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तदा अगस्त्यवचनाच्चैव जग्राहैन्द्रं शरासनम् खड्गं च परमप्रीद तूणी चाशयसायकौ वसतस्तस्य रामस्य वने वनचरैः सह ऋषयोऽभ्यागमन् सर्वे वदायासुररक्षसां स तेषां प्रतिशुस्राव राक्षसानां तदा वने प्रतिज्ञातश्च रामेण वधः संयदि राक्षसां ऋषीणामग्निकल्पानां दण्डकारण्यवासिनां तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी ततः शूर्पणखा वाक्यात् उद्युक्तान् सर्वराक्षसान् गरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजगानरणे राम तेषां चैव पदानुगान् वने तस्मिन् निवसता जनस्थाननिवासिनां रक्षसां निगतान्यासन् सहस्राणि चतुर्दश ततो ज्ञातिवतं श्रुत्वा रावणक्रोधमूर्छितः सगायं वरयामास मारीचं नाम राक्षसं वार्यमाणसुबहूष मारीचेन स रावणः न विरोधो बलवदा क्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगाम सगमारीच तस्यासमपदं तदा तेन मायाविना दूरम् अववाह्य नृपात्मजौ जहार भार्यां रामस्य कृद्रं हत्वा जटायुषं कृद्रं च निगतं दृष्ट्वा हृदां श्रुत्वा च मैथिलीं राघवशोकसन्तप्त विललापाकुलेन्द्रियः ततस्तेनैव शोकेन कृद्रं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं सन्ददर्शः कबन्धं नाम रूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहु ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणाम् अभिगच्छेति राघवं सोऽप्यगच्छन्महातेजा शबरीं शत्रुसूदनः शबर्या पूजितः सम्यक् रामो दशरथात्मजः पम्बातीरे हनुमता सङ्गतो वानरेणः हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः आदितस्तद्यथा वृत्तं सीतायाश्च विशेषतः सुग्रीवश्चापि तत्सर्वं श्रुत्वा रामस्य वानरः चकार सख्यं रामेण प्रीतचैवाग्निसाक्षिकं ततो वानरराजेन वैरानुकथनं प्रति रामाया वेदितं सर्वं प्रणया दुःखितेन च प्रतिज्ञातं च रामेण तदा वालीवधं प्रति वालिन्यश्च बलं तत्र कथयामास वानरः सुग्रीवः शङ्कितश्चासीत् नित्यं वीरेण राघवे राघवप्रत्ययात्तं तु दुन्दुभे कायमुत्तमं दर्शयामास सुग्रीव महापर्वतसन्निभं
उस्मयित्वा महाबाहु प्रेक्ष्यश्चास्ति महाबलः पादाङ्गुष्ठेन चिक्षेप सम्पूर्णं दशयोजनं बिभेद च पुनः सालान् सप्तैकेन महेशुना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा तदप्रीतमनास्तेन विश्वस्तः स महाकविः किष्किन्धां रामसहित जगामच्च गुहां तदा ततो गर्जत् हरिवर सुग्रीवो हेमपिङ्गलः तेन नादेन महदा निर्जगाम हरीश्वरः अनुमान्यत्तदा तारां सुग्रीवेण समागतः निजगान च तत्रैनं शरेणैकेन राघवः ततः सुग्रीववचनात् हत्वा वालिनमाधवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयत् सजः सर्वान् समानीय वानरन् वानरर्षभः दिशः प्रस्तावयामास ऋतुच्छुर्जनकात्मजाम् ततो हृद्रस्य वचनात् संवादेर्हनुमान् बली शतयोजनविस्तीर्णं पुप्लुवे लवणार्णवं तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीम् अशोकवनिकां गदां निवेदयित्वा विज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणं पञ्चसेनाग्रहान् हत्वा सप्तमन्त्रीसुधानपि शूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्येनोन्मुक्तमात्मानं ज्ञात्वा पैदामहाद्वरात् मर्शयन् राक्षसान् वीर इन्द्रिन्नस्तान् यदृच्छया ततो दग्ध्वा पुरीं लङ्कां हृदे सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायात्मका कविः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं न वेद यदमेयात्मा दृष्टासीदेति तत्त्वतः ततः सुग्रीवसहित गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रसरितां पतिः समुद्रवचनाच्चैव नलं सेतुमहारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाधवे रामसीतामनुप्राप्य परां प्रीतामुपागमत् तामुवाच ततो राम परुषं जनसंसदि अमुष्यमाणा सा सीता विवेश ज्वलनं सति ततोऽग्निवचनात् सीतां ज्ञात्वा विगतकल्मषां बभौ रामः सम्प्रकृष्ट पूजितः सर्वदैवतैः कर्मणा तेन महदां त्रैलोक्यं सचराचरं सदेवर्षिगणं तुष्टं राघवस्य महात्मनः अभिषिच्य च लङ्कायां राक्षसेन्द्रं विभीषणं कृतकृत्यस्तदा राम विज्वरप्रमुमोदः देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो राम पुष्पकेण सुहृद्धृतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं राम हनूमन्तं व्यसर्जयत् पुनराख्यायिकां जल्पन् सुग्रीवसहितस्तदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामसीतामनुप्राप्य राज्यं पुनरवाप्तवान् प्रकृष्टमुदितो लोक तुष्टपुष्टसुधात्मिकः रामयो ह्यरोगश्च दुर्भिक्ष भयवर्जितः न पुत्रमरणं किञ्चित् द्रक्ष्यन्ति पुरुषा क्वचित्
नार्यश्चाविधवा नित्यं भविष्यन्ति पतिव्रताः न चाग्निजं वयं किञ्चित् नाप्सु मज्जन्ति जन्तवः न वातजं वयं किञ्चित् नाभिज्वरकृतं तदा न चापीचुद्वयं तत्र न तस्तरवयं तथा नगराणि च राष्ट्राणि धनधान्ययुधानि च नित्यं प्रमुदिता सर्वे युधा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहूसुवर्णकैः गवाङ्कोट्ययुधं दत्त्वा ब्रह्मलोकं प्रयास्यति असङ्ख्येयं धनं दत्त्वा ब्राह्मणेभ्यो महायशाद राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मे नियोज्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं प्रयास्यति इदं पवित्रं पापघ्नं पुण्यं वेदैश्च संविदं यप्पठेद् रामचरितं सर्वपापै प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्र पौत्र सगण प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात् साक्षत्रियो भूमिपतित्वमीयात् वणिज्जनपण्यबलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे श्रीरामायणकथासंक्षेपो नामः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव रामचन्द्र नमोऽस्तु ते।